व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागतीश। संस्कृत शौर्यम् इति पटले सम्बद्धाः समेपि विद्वांसः समेपि छात्राः अन्ये जिज्ञासवः सज्जनाः एतस्य पटलस्य संस्थापकः संचालकश्च सर्वेषाम् एतस्मिन् सारस्वत कार्यक्रमे स्वागतं वर्तते। यस्तने तावत् अथ शब्दानुशासनम् इति विषये विचारः सञ्जातः। अनन्तरं केषां शब्दानाम् इति प्रश्ने लौकिकानां वैदिकानाम् इत्यकथनं तत्र लौकिकविषये गौः अश्वः पुरुषः हस्ती शकुनिः मृगः ब्राह्मणः इत्यादि उक्तमासीत्। अथ च वैदिका खल्वपि इत्यनेन षण्णोदीर्भिः इत्यादि सर्वमुक्तमासीत्, यस्य व्याख्यानं ह्यस्तने सञ्जातम्। अद्य तत्रैव किञ्चित् विचार्य अग्रे वयं विचारयामः। तत्र लौकिक वैदिक शब्द वर्तते। तत्र एतस्मिन् विषये कैयटः कथयति लोके विदिताः इति लौकिकाः, वेदे विदिताः इति वैदिकाः। अत्र सर्वलोकाभ्यां ठञ् लोक सर्वलोकाभ्यां ठञ् इति सूत्रेण ठञ् प्रत्यये कृते सति लौकिक शब्दः वैदिक शब्दः निष्पद्यते। अथवा भावार्थे आध्यात्मिकत्वात् ठञ् इत्यपि प्रदीपः कथयति। तेन वेदे भाव वैदिकाः लोके भाव लौकिकाः इत्येवं समादधाति। पुनः प्रश्नः भवति यत् लोके यथा लौकिक शब्दाः सन्ति तथैव वैदिक शब्दाः अपि सन्ति। तेन वैदिक शब्दाः अपि लौकिकाः भवितुम् अर्हन्ति। लोके सर्वेषां सत्तायाः प्रतीतेः सत्त्वात्, अतः यथा वैदिकाः शब्दाः लौकिक तत्र सन्ति तेऽपि लौकिकाः भवितुम् अर्हन्ति लोके प्रयुक्तत्वात्। लौकिकाः शब्दास्तु सन्त्येव। तर्हि कथं लौकिकानां वैदिकानाम् इत्युक्तं वर्तते? एतस्य विषये प्रदीपकारः तत्र द्विधा समादधाति। पूर्वं कथयति ब्राह्मणः आयातः वसिष्ठोऽपि आयातः इति ब्राह्मण वसिष्ठ न्यायेन तत्र समाधानं दत्तम् प्रदीपकारेण। यतो हि यद्यपि वसिष्ठो ब्राह्मणः, तो ब्राह्मणः आयातः इति कथनेन वसिष्ठस्यापि आनयनं सिद्धं। पुनः वसिष्ठोऽपि आयातः इति कथनं वसिष्ठस्य तत्र प्राधान्यं दर्शनाय, तस्य वैशिष्ट्यं दर्शनाय इति वक्तुं शक्यते। एवमेव लौकिकानां कथनेन लौकिकानां वैदिकानां सर्वेषां ग्रहणं भवितुमर्हेत्। तथापि यद् वैदिकानाम् इत्युक्तं वर्तते तो वैदिक शब्दानां महत्त्वदर्शन इति एकं समाधानम्। अपरं समाधानं वर्तते यत्र लोके द्विधा शब्दाः प्रसिद्धाः सन्ति। संस्कृत शब्दाः भाषा शब्दाश्च। अतएव वेदे च केवलं वैदिक शब्दाः, तत्र सामान्य संस्कृतेतर शब्दाः तत्र सन्ति। यथा लोके कर्णैः इति रूपं भवति,
वेदे च कर्णेभिः इत्यपि रूपं भवति। कर्णैः इत्यप्युज्यते, कर्णेभिः इत्यप्युज्यते। लोके जनाः इति रूपमेव प्रसिद्धं वर्तते। वेदे जनासः इत्यपि रूपं प्रसिद्धं वर्तते। अतः वेद वैदिक शब्दानां वैशिष्ट्य दर्शनाय तत्र वैदिकानाम् इत्युक्तं वर्तते। लोकेऽपि भाषा शब्दानां ग्रहणं न भवेत्, साधु शब्दानामेव ग्रहणं स्यात् इति लौकिकानां वैदिकानाम् इत्युक्तं वर्तते तेषाम्। अपि च एकः प्रश्नः पुनरपि उदेति यत् गौरश्वः पुरुषः अस्ति इत्यपि एतत् समाधानम् अस्माभिः पूर्वं दत्तमासीत्। तथापि एकम् अपरमपि समाधानम् अवलोक्यते। किमस्ति तत्? यतोहि तैत्तिरीय ब्राह्मणे उक्तं वर्तते गौ शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः। अत एतस्मिन् मन्त्रे गौः इत्यस्य, अश्वः इत्यस्य, पुरुषः इत्यस्य, ब्रह्म इत्यस्य, ब्राह्मण इत्यस्य तत्र शान्ति विषये तादृशं स्वरूपम् उक्तं वर्तते। अतएव एतेषां शब्दानां गौः, अश्वः, पुरुषः एतेषां ग्रहणं वर्तते। एकः तत्र अपरोऽपि विचारः वर्तते यत् हस्ती इत्यस्य, शकुनिः इत्यस्य, मृगः इत्यस्य एतेषां कथनं कथमस्ति। यद्यपि अस्माभिः कथितं यत् तत्तत् प्राणिनां बोधने तत्सर्वेषां तन्माध्यमेन सर्वेषां तद् वर्गीयाणां प्राणिनां बोधना एव तादृशं स्वरूपं दत्तमासी वर्तते। तथापि अत्र अपरमपि तत्र कारणमस्ति यत् एतेषां सर्वेषां माङ्गलिकत्वमपि वर्तते। गौर् इत्यस्य माङ्गलिकत्वमस्त्येव, अश्वः इत्यस्यापि वर्तते। अश्वः अपि वेदे तत्र विशेषतः तत्र बहुषु स्थलेषु अश्वस्य यागक्रियायाम् उपयोगः भवति, न केवलम् अश्वमेधयागे अन्यत्रापि भवति। एवमेव पुरुषः इत्यत्रेण पुरुषः केवलं सामान्यः पुरुषः नास्ति, अपि तु परमात्मा श्रीमन्नारायण अत्र पुरुषपदेन अत्र उच्यते। यदा सहस्रशीर्षः पुरुषः इत्यत्र पुरुषशब्दस्य उत्पत्तिर्वर्तते। एवमेव शकुनिः मृगः। शकुनि इत्यस्य पक्षिणां यज्ञग्रहणं भवत्येव, किन्तु शकुनिः इति शब्दः तत्र किं नाम तत्र दर्शने तेषां तत्र माङ्गलिकत्वं वर्तते। अतएव शकुनिः इत्यस्य कथनम् अत्र वर्तते। मृगः इति कथनेन केवलं मृगः इत्यस्य बोधः भवति, अन्येषामपि पशूनां तत्र पशूनां बोधः भवति इत्युक्तमस्ति। एवम् अत्र ब्राह्मण इत्युक्ते ब्राह्मणाः अपि वेदे सम्बद्धाः इति तेऽपि माङ्गलिकाः कथिताः सन्ति। इत्थम् अत्र विचारः ह्यः अपि कृतः आसीत्, अद्यापि एतस्मिन् विषये कश्चन विचारः भवतां समक्षं प्रकटितः वर्तते। तत्र पुनः अपि अद्य एकः प्रश्नः उदेति यत्र गौः पूर्वम् इति शब्दः वर्तते, अतः प्राधान्यात् पूर्वं गौरित्येव शब्दः भाष्यकारेण स्वीकृतः विचाराय। तत्र भाष्यकारः कथयति अथ गौरित्यत्र कः शब्दः। गौरित्यत्र कः शब्दः तत्र भवति। अयं प्रश्नः कथं भूतः वर्तते। यद् गौरित्यत्र कः शब्दः इत्यस्य प्रश्नस्य कः आशयः।
अत्र प्रश्नस्य आशयः वर्तते यत् यदा गौः इत्युच्यते तदा गौरिति विज्ञाने तत्र अनेके पदार्थाः प्रतिभासमानाः भवन्ति, यथा द्रव्यं, क्रिया, गुणः, जातिः, अन्ये केचन अपि तेषां भानं भवितुम् अर्हति। अतएव अत्र प्रश्नः भवति यत्र गौर इत्यत्र कः शब्दः, द्रव्यं शब्दः, गुणः शब्दः, जातिः शब्दः, क्रिया शब्दः, कः तत्र स्थितः शब्दः भवितुम् अर्हति इति प्रश्नः। प्रदीपकारः अत्र वदति यत् अयं गौः अयं शुक्लः इति शब्दार्थयोः अभेदेन लोके व्यवहारदर्शनात् शब्दस्वरूप निर्धारणाय पृच्छति अथेति। अर्थात गुणगुणिनोः तत्र अभेदः दृश्यते। शुक्लः पटः, शुक्लः गौः एवं तत्र विचारः भवति। तेन विशेषण भावस्य तत्र सत्त्वात् अभेद प्रतीति भवति। अत्र कः शब्दः इति तत्र जिज्ञासा भवितुम् अर्हति। अत्र शब्दपदेन कस्य ग्रहणं स्यात्? अतएव अत्र यानि वस्तूनि प्रतिभासमानानि सन्ति गौर इत्यत्र उच्चारणे तेषु कः शब्दः इति प्रश्नः उदेति। एतस्मिन् विषये यद्यपि अभेदस्य प्रतीतिः न केवलं गुणगुणिनो भवति, अपि तु क्रियावतोरपि अभेदः भवति, शब्दार्थयोरपि अभेदः प्रतीयते। तत्र प्रश्नः यः वर्तते एतस्मिन् विषये यत् यस्य शब्दस्य उच्चारणम् अस्माभिः क्रियते तत्र शब्दपदेन कस्य ग्रहणं भवेत्। अत्र भाष्यकारः उत्तरति किं यत्तत् शासनालांगूल ककुदखुर विषाण्यर्थ रूपम स शब्दः। अर्थात तत्र शब्दस्य गौरित्यस्य उच्चारणेन यः कश्चन प्राणी यह शासनावान, लांगूलवान, ककुदवान, खुरवान, विषाणवान वर्तते तस्य ग्रहणं भवति वा? किं तादृश अर्थरूपः शब्दः अस्ति इति प्रश्नः उदेति। अत्र अयं शब्दः भवितुमर्हति न वा इति प्रश्नः। यतोहि यस्य निर्देशः अस्माभिः क्रियते शासनालांगूल ककुदखुर विषाण्यर्थ रूपम किं यत् सः शब्दः इति रूपेण, अत्र वस्तुतः शब्दस्य यत् स्वरूपं वर्तते तो शब्दः कीदृशः? यतोहि अस्माभिः श्रुतः पठितश्च वर्तते। श्रोत्रग्राह्यो गुणः शब्दः। शब्दः श्रोत्रग्राह्यः भवति।
अयम तु पुरोदृश्यमानः यः प्राणी विशेषः वर्तते तस्य तु ग्रहणं चक्षुषा भवति, चक्षुर्भ्यां भवति, न तु तस्य श्रोत्रेन्द्रिय ग्रहणं भवति। तर्हि कथम एतस्य शब्दत्वं स्यात्? अतएव विचार्य वदति नेत्याह द्रव्यं नाम तत्। यतो हि इदं यद्द्रव्यं तत् चक्षुरिन्द्रिय ग्राह्यं वर्तते, श्रोत्रग्राह्यं नास्ति। शब्दस्तु श्रोत्रग्राह्यं भवति। अतएव कैयटः कथयति भिन्नेन्द्रियग्राह्यत्वात् न द्रव्यं शब्दः अपितु द्रव्यम एव वर्तते चेत अत्र शब्दपदेन द्रव्यस्यैव ग्रहणं स्यात्। तर्हि भाष्यकारेण आदौ द्रव्यानुशासनम् इति एव कथनीयं भवेत्, शब्दानुशासनं कथनस्य का आवश्यकता? यतो हि भाष्यकारेण अथ शब्दानुशासनम् इति वाक्यम् उक्तं वर्तते तस्मात् हेतोः अत एतत् द्रव्यमेव वर्तते, शब्दपदवाच्यम् एतन्नास्ति। शब्दपास् यतो हि एतत् चक्षुरिन्द्रियग्राह्यं वर्तते यथा पूर्वम् उक्तम्। अतएव नागेशभट्टः शब्दस्य लक्षणमत्र उपात्तं सामान्य व्यतिरिक्तत्वे सति श्रोत्रेन्द्रियग्राह्यत्वं हि शब्दलक्षणम्। सामान्य व्यतिरिक्ते सति अर्थात सामान्यम नाम जाति, तो जाति व्यतिरिक्ते सति श्रोत्रेन्द्रियग्राह्यत्वं शब्दलक्षणं शब्दस्य लक्षणम् इत्युक्तं वर्तते। तादृशं शब्दत्वं द्रव्ये नास्ति। चक्षुरिन्द्रियग्राह्यत्वात् न तु श्रोत्रेन्द्रियग्राह्यत्वात्। तस्मात् हेतोः एतस्य शब्दत्वं नैव सिद्ध्यति। पुनः तत्र उच्यते, प्रश्नः एव भवति यत् तर्हि तदिंगितं चेष्टितं निमिषितं स शब्दः, अर्थात या क्रिया भवति, यतो हि क्रियायां पूर्वं तत्र इंगनं चेष्टा निमेषनम् इत्यादि भवति, तत् किं शब्दः? यतो हि अत्र शरीर व्यापारः, शरीर स्पन्दः, अक्षि व्यापारः इत्यादिकं यद् दृश्यते सः शब्दपदवाच्यः वर्तते न वा इति प्रश्नः भवति। भाष्यकारः उत्तरति अयमपि शब्दः नास्ति। किमस्ति तत्? क्रिया नाम सा। क्योंकि एवं भूताः क्रियाः कथ्यन्ते, क्रियाः अपि तत्र चक्षुरिन्द्रियग्राह्याः भवन्ति, न तु श्रोतेन्द्रियग्राह्याः, अतः अत्रापि शब्दत्वं नास्ति। पुनः प्रश्नः भवति यत्तर्हि शुक्लो नीलः कपिलः कपोतः इति स शब्दः, अर्थात ये शुक्लादयः रूपवाचकाः शब्दाः सन्ति, तत्र तेषां यः अर्थः शुक्लः नीलः कपिलः कपोतः इति किं स शब्दः, तत्र आचार्यः वदति नेत्याः गुणो नाम सः। पुनः अपि प्रश्नः भवति यत्तर्हि भिन्नेष्वभिन्नं छिन्नेष्वच्छिन्नं सामान्यभूतं स शब्दः, अर्थात यद् भिन्नेषु अभेदतया प्रतीयते तत्र छिन्नेष्वपि तत्र अछिन्नतया प्रतीयते, अर्थात तत्र नित्यतया प्रतीयते। एवं भूतः सामान्य भूतः यः शब्दः सः शब्दः अस्ति न वा इति प्रश्नः भवति। अत्र भिन्नेषु अभिन्नम् इत्यनेन
सामान्यस्य एकत्वं सूचितं वर्तते। एवमेव छिन्नेषु अछिन्नमिति कथनेन सामान्यस्य तत्र नित्यत्वं सूचितम्। अर्थात नित्यत्वे सति अनेक संवेतत्वं जातित्वम् इति जातिलक्षणम् आगतं वर्तते। इत्थम् एतेषु सर्वेषु प्राणिषु विद्यमानं यत् सामान्यं स शब्दः किं भवितुमर्हति इति प्रश्नः भवति। भाष्यकारः कथयति नेत्याः आकृतिर्नाम सा, अर्थात आकृतिर्वर्तते, जातिः वर्तते, सः शब्दः न भवितुमर्हति। अत्र एकः विचारः उपस्थितः भवति। प्रदीपकारः अत्र सामान्यभूतम् इति शब्दम् आदाय कथयति सत्याख्यं महासामान्यं गोत्वादेः सामान्य विशेषस्य उपमानं दृष्टं सामान्यम् इव सामान्यभूतम्। भूत शब्दः उपमार्थे यथा पितृभूत इति। अर्थात अत्र सामान्य शब्दः केवल सामान्य जाति वाचकः नास्ति, अपितु सर्वासु जातिषु विद्यमाना या महासत्ता रूपा जाति सा एव अत्र सामान्य पदेन उच्यते। यथा सर्वाः जातयः गोत्व, मनुष्यत्व, पशुत्व, पक्षित्व प्रभृतयः अनेकाः जातयः सन्ति। तासु सर्वासु जातिषु महासत्ता रूपा एका जाति भवति। तो अत्र तत्र सामान्य भूत इत्यत्र भूत शब्दः उपमार्थे वर्तते। अर्थात यथा महासत्ता बहुषु तिष्ठति नित्या भवति तथैव इयं जातिरपि नित्या वर्तते अनेकेषु विद्यमाना भवति। तो तद्वद् अर्थात महासत्ता तुल्यमेव इयं जाति भवति इति एतत् तात्पर्यं वर्तते। यथा कश्चन पितृसदृशः भवति तत्समानवयस्कः तत्समान स्नेहकारकः तत्र पितृभूत इति पदस्य व्यवहारः भवति। तथा अत्रापि नागेशभट्टः एतस्मिन् विषये स्वकीयम् अरुचिं सूचयति। सः कथयति वृक्षवद आम्रः इत्याद्यापत्तेः सामान्य श्रुतेः सर्व सामान्य विषयत्वेन प्रवृत्तायाः संकोचे कारणाभावाच्च उपमा कथनस्य प्रकृतेः अनुपयोगाच्च अध्याहारे गौरवाच्च नेदं युक्तम्। किन्तु स्वरूपाचि सः वृद्धि संज्ञा सूत्र सभाष्य प्रयोगस्य प्रमाणभूतः इत्यस्य स्वयं करिष्यमाणे व्याख्यान रीत्यापि व्याख्यान संभवात्। पितृभूत इत्यत्रापि अन्यत्र शब्द प्रयोगः सादृश्यपरः इति सादृश्य प्रतीति न तु अस्य सादृश्यवाचकत्वे मानमस्ति इति रूपेण प्रतिपादितम्। तात्पर्यम् इत्थमस्ति एतस्य यत् अत्र वस्तुतः सामान्य भूत शब्दे तत्र सामान्य शब्दः सभूतः अर्थात अत्र स्वरूपवाची वर्तते। भूत शब्दः सामान्य स्वरूपः एवं रूपेण तत्र तात्पर्यमागच्छति। अतः सामान्य श्रुतेः सर्वसामान्य विषयत्वेन प्रवृत्तः यथा सामान्य शब्दः सर्वसामान्य विषयप्रयुक्तः वर्तते। तो सामान्य शब्दः केवलं महासत्तायाः एव बोधकः वर्तते। एवं रूपेण संकोचः अत्र न करणीयः।
अथ च उपमा कथनस्य किमपि तात्पर्यं नास्ति। उपमा कथनेन कस्य प्रतीतिः स्यात् इत्यपि न तथा वर्तते। समाद्धेतोः अत्र उपमा कथनस्य आवश्यकता नास्ति। अतएव प्रमाणभूतः आचार्यः दर्भ पवित्रपाणि इति रूपेण तत्र उक्तं वर्तते बुद्धिसंज्ञा सूत्रे विधिरादि सूत्रे। तत्रापि प्रमाणभूतः इत्यस्य प्रमाणस्वरूपः इत्येव अर्थः कृतः वर्तते। तर्हि प्रश्नः भवति पितृभूतः इत्यत्र कथं सादृश्यबोधनं भवितुमर्हेत्? तदा उच्यते अन्यत्र शब्दप्रयोगः सादृश्यपरः। तत्र अन्यत्र शब्दः कदाचित् सादृश्यपरः अपि भवति इति रीत्या सादृश्यप्रतीतिः वर्तते। अत्र विचारः क्रियते किमत्र भवितव्यम्। एतस्मिन् विषये एका चर्चा करणीया भवति। यतोहि आचार्याः भर्तृहरयः अपि महाभाष्ये एकां टीकां लिखितवन्तः सन्ति। सा टीका भवति दीपिका टीका। तो दीपिका टीकायां ते विचारं कृतवन्तः सन्ति। तेपि तादृशमेव व्याख्यानं कुर्वन्ति यथा व्याख्यानं तत्र कैयटमहोदयाः कुर्वन्ति। तेषां कथनं वर्तते भूतशब्दः उपमावाची तत्र येषाम् अर्थान्तरभूता जातिः तेषां विशिष्टेषु गोपिण्डेषु अनुवर्तमानं गोत्वं तेषां सामान्यं नाश्वादीनां सर्वेषां तदपेक्षया उपमा सम्बन्धः। एवं रूपेण भर्तृहरिरपि भूतशब्दस्य उपमावाचित्वं स्वीकरोति। तथैव तस्य अनुकरणं कैयटोऽपि करोति। अपि च कैयटः स्वयमेव स्वकीये मंगलाचरणे प्रतिज्ञां विदधाति। भाष्यब्दि क्वाति गंभीरः क्वाहं मंदमतिस्ततः छात्राणाम् उपहास्यत्वं यास्यां कुशुनात्मनां तथापि हरिबद्धेन सारेण ग्रंथसेतुना क्रममाणः शनैः पारं तस्य प्राप्तास्मि पंगुवत्। अर्थात यत् महाभाष्यस्य यत् व्याख्यानं वर्तते तत् महाभाष्यम् अतीव गंभीरं वर्तते। तत्र मदीया प्रवृत्तिः सरलया रीत्या न भवितुमर्हति। अतएव तत्र या टीका भर्तृहरिणा तत्र विहिता वर्तते तया माध्यमेनैव अहम् एतस्य ग्रन्थस्य सम्यक् व्याख्यानं करिष्यामि करोमि वा एवं रूपेण तादृशं प्रतिज्ञा विधानं विहितं प्रदीपकारेण। अतएव सैव भाषा अत्रापि आश्रिता। अनेन वाक्येन प्रतीयते यत् सम्पूर्णमपि कैयट व्याख्यानं भर्तृहरि सम्मतं वर्तते। अत्र सामान्यभूतम् इत्यस्य किं तात्पर्यं भवति? कथं वा एतस्य व्याख्यानम् अस्माभिः स्वीकरणीयं वा न वा स्वीकरणीयं? यतोहि भगवान् भाष्यकारस्तु सामान्यभूतः भूतम् इति शब्दं प्रयुक्तवान्। नागेशः तस्य विषये भूतशब्दः स्वरूपवाची इति वदति। भर्तृहरिः कैयटश्च भूतशब्दः उपमावाची वर्तते इति स्वीकरोति। अत्र निर्णयः कः भवेत्? कस्य मतम् अत्र उचितं वर्तते इत्यपि विचारः अस्माभिः करणीयः। यतोहि यद् भाष्यव्याख्यानम् अनेन जनेन क्रियते
न केवलं सामान्यरीत्या केवलं शब्दानाम् अर्थपरिज्ञानाय अपि तु ये विचाराः परम्परायां सन्ति तेषामपि सम्प्रेषणं ज्ञानं वा भवतां भवेत् इति कृत्वा एतादृशः विचारः अस्माभिः दीयते। अत्र विचार्यते वैयाकरणः मूलतः अद्वैत सिद्धान्तवादिनः सन्ति। अद्वैत मते ये सिद्धान्ताः तादृशा एव सिद्धान्ताः वैयाकरणानां वर्तन्ते। अद्वैत सिद्धान्ते परमार्थ सति एकैव जातिः महासत्ताख्या परब्रह्म स्वभाव तस्य एव गोत्वादि जाति भेदेन विवर्ते व्यवहारः भवति। वाक्यपदीये अपि कथितं वर्तते संबंधि भेदा सत्यैव विद्यमाना गवादिषु जातिरित्युच्यते तस्यां सर्वे शब्दाः व्यवस्थिताः। अर्थात संबंध भेदात् या महासत्ताख्या जाति भवति स एव विद्यमाना गवादिषु प्रतीयते तत्र सा जाति इति पदेन उच्यते। तस्यां सत्तायां या जात्यां सर्वे शब्दाः व्यवस्थिताः भवन्ति। एतस्य टीकां कुर्वन् हेलाराजः अपि तथैव विदधाति। वक्षमाणैः आश्रयादिभिः स्वसम्बन्धिभिः विद्यमाना उपचारि भेदा गवाश्वादिषु सत्यैव महासामान्यमेव जाति। गोत्पश्वादिका अपर सामान्य नान्य परमार्थ भिन्ना सा विद्यते। तथा ही गोः सत्ता गोत्वं नापरान्वयी प्रतिभासते एवं अश्वस्य सत्ता अश्वत्वम् इत्यादि वाच्य। तस्यामेव गवादि भेद भिन्नायां सत्याख्यायां जातौ सर्वे गवादयः डिठादः शब्दाः वाचकत्वेन व्यवस्थिताः इति असाङ्कर्येण नियतोपाधिवशात् जात्यभिधायिनः सिद्धाः इति तत्र उक्तं वर्तते। अस्यार्थः किमस्ति? सत्यैव परब्रह्म स्वरूपा गवाश्वादि संबंधि भेदात् गोत्व अश्वत्व जाति भेदेन विवर्ते सति गवादिषु विद्यमाना गोत्वादि जाति इत्युच्यते। तस्यामेव गवादि भेद भिन्नायां सर्वेषां शब्दानां अविधेय भूतायां सर्वे शब्दाः वाचकत्वेन व्यवस्थिताः सन्ति इति सामान्येन तस्य कथनं जायते। सा एव जातिः तत्र त्वतल इत्यादि प्रत्ययैः प्रतीयते। उक्तमेव तत्रैव भर्तृहरिकारिकायां तां प्रातिपदिकार्थं च धात्वर्थं च प्रचक्षते। सा नित्या सा महानात्मा तामाहु त्वतलादयः इति हरिकारिकया ज्ञायते। यथा तु प्रातिपदिक प्रत्ययरूपाणां सर्वेषां शब्दानां वाच्य सत्ता सर्वशब्द प्रवृत्ति निमित्त भूता यथा यथम गवादि व्यक्ति विशेष रूपा भिन्ना उपाधियुता अभिन्ना भिन्ना तत्तद भाव प्रत्याविधेय अभवति। यथा गोत्वम अश्वत्वम, तो गोत्वेन अश्वत्वेन यद्यपि जातित्वेन सर्वा एका एव जाति महासत्याख्या वर्तते तद्भिन्नतया तादृशी प्रतीयते। अतएव अत्र कैयटः कथयति यत् अत्र सत्ताख्यं महासामान्य गोत्वादे सामान्य विशेषस्य उपमानं निर्दिष्टम् उक्तं वर्तते कैयटे। यद्यपि प्रमाणभूत इतिवत् अत्राभूत शब्दः प्राप्तिवाची भवितुमर्हति इति नागेश कथनम् उचितं दृश्यते। तथापि एवं नास्ति यत् सर्वे शब्दाः तम् एव अर्थं सर्वत्र कथयन्ति। अतएव नागेश भट्टेनापि अयं विचारः प्रदत्तः अन्यत्र शब्द प्रयोगः सादृश्यतः। तेन अत्रापि भूत सामान्य भूत इत्यत्रापि भूत शब्दः उपमावाची लक्षणया स्वीकर्तुं शक्यते। यथा पितृभूत इत्यत्र स्वीकृतं नागेश भट्टेनापि। फलतः सर्वत्र
अत्र यथा शास्त्रानुसारेण एषा व्यवस्था वर्तते, अत्र यः प्रयोगः सामान्यभूतम् इति वर्तते कैयटस्य, तत्र भूतशब्दः उपमावाचित्वेनैव स्वीकरणीयः, न तु नागेशदृष्ट्या तस्य स्वीकारः आवश्यकः भवति, यतोहि एतस्य पोषणं भर्तृहरिणापि क्रियते। एवं कश्चन विचारः अत्र नूतनतया कृतः वर्तते। भाष्यकारः कथयति नेत्याः आकृतिर्नाम सा, आकृतिर्नाम जातिः, यस्य पूर्वं विचारः सञ्जातः। यतो हि पदार्थः कः भवति, तत्र न्यायसूत्रं वर्तते जात्याकृति व्यक्तयः पदार्थः। तो इति न्यायसूत्रवशात् तत्र जाति आकृति व्यक्ति, जाति आकृति इत्यत्रापि भिन्नता वर्तते। आकृतिः तत्र जाति ग्राहिका भवति। तत्र एतस्य विचारः सिद्धान्तकौमुद्यां जातिरस्रि विषयादयोधात् इति सूत्रे विशेषरूपेण आगतं वर्तते। तत्र अत्र आकृतिर्नाम शास्त्रे यद्यपि आकृति इति कथनेन अवयव संस्थान विशेषः प्राप्यते, किन्तु अत्र अवयव संस्थान विशेषे यल्लक्षणम् अत्र दत्तं वर्तते भिन्नेषु अभिन्नं छिन्नेषु अछिन्नं। भिन्नेषु अभिन्नम् अर्थात बहुषु एकत्वेन प्रतीयमानम्। यथा मनुष्यत्व जाति, बहुषु मनुष्येषु तत्र मनुष्यत्वं जाति वर्तते, किन्तु मनुष्यत्वम् एकमेव सर्वत्र प्रीति, माने सर्वत्र तुल्यमेव प्रतीयते। फलतः भिन्नेषु अभिन्नं प्रत्येकं व्यक्तिषु विद्यमाना मनुष्यत्व जातिः एकैव भवति। छिन्नेषु अछिन्नम्, एकस्य मनुष्यस्य मरणेपि मनुष्यत्व जातेः मरणं न भवति इति कृत्वा छिन्नेषु अछिन्नम् अर्थात् नित्यं वर्तते। अतएव जातेर्लक्षणं वर्तते तत्र नित्यत्वे सति नित्ये सति एक विद्यमानत्वं जातित्वम्, अर्थात् यः नित्या वर्तते अनेकेषु विद्यमाना वर्तते। तो अत्र एतद् यद् जाति लक्षणं वर्तते, सामान्य लक्षणं वर्तते, तत्र आकृति आकृतौ कथं स्यात्? आकृति अवयवसंस्थान विशेषः, अवयवसंस्थान विशेषः यः वर्तते सोऽपि अनित्यः वर्तते, बहुषु विद्यमानः भवति, सः एकः एव नास्ति, भिन्ना भिन्ना प्रतीयते। अतएव अयं रमेशः, अयं रजनी, इयं रजनी, इयं तत्र जया, एवं रूपेण तत्र भिन्नः स्त्रीषु पुरुषेषु तादृशः व्यवहारः वर्तते। अवयव संस्थान विशेषस्तत्र भिन्नत्वात् किञ्चित् वैभिन्यं भवत्येव सर्वत्र। तर्हि तत्र अत्र आकृतिर्नाम सा इति कथनं कथं जायते इत्येव प्रश्नः भवति। यद्यपि अयं प्रश्नः कुत्रापि नोत्थापितः, तादृशः कश्चित् विचारः एव कुत्रापि नास्ति, तथापि एतस्य जनस्य मनसि अयं प्रश्नः उदेति। एतस्य तत्र विचारः कथं भवेत्? अत्रोच्यते यद्यपि अवयव संस्थानम् आकृतिः इति वक्तुं शक्यते, सा च भिन्ना भिन्ना वर्तते, एकैव नास्ति, किञ्चित् भिन्नता प्रतीयत एव, किन्तु तादर्थे ताच्छाप्यम् इत्यपि विचारः भवति। यतो हि अवयवसंस्थानेन जातेः ग्रहणं क्रियते इति कृत्वा आकृतौ जातित्व आरोपः। एवं रीत्या अत्र आकृतिः जातिः इत्युच्यते। अत्र कैयटग्रन्थः नास्ति आकृतिर्नाम सा इत्यस्मिन् विषये। अत्र भर्तृहरि किञ्चित् विचार्यते। आकृतिरिति
न तत्संस्थान अर्थात आकृति इति कथनेन अवयव संस्थानस्य ग्रहणं न करणीयम् किं तर्हि जातिरेव जातिरित्यस्य ग्रहणं करणीयम् अत्र उच्यते आकृतिपदेन जातेः ग्रहणं कुत्रापि कृतं वा एतस्मिन् विषये भर्तृहरि कथयति आकृत्यभिधानाद्वैकं विभक्तौ वाजप्यायनः अत्र एतादृशः विचारः सञ्जातः अत्र आकृत्यभिधानाद्वैकं विभक्तौ वाजप्यायनः इति वाक्ये आकृतिशब्दः जातिबोधकत्वेन तत्र उपात्तः वर्तते अतएव अत्र अर्थात वेदे आकृतिशब्दः जात्यभिधायकोऽपि पठितो वर्तते अनेन ज्ञायते अतएव आकृतिशब्दः अत्र जातिवाचको भवति तर्हि एतस्य व्युत्पत्ति का स्यात् येन आकृतिशब्दः जातिबोधकः स्यात् आक्रियते अनया इति आकृति इति व्युत्पत्तिरपि बोधिता वर्तते आक्रियते इति भिद्यते पदार्थान्तरेभ्यः इत्याकृतिः अवयवस्थान विशेषः किन्तु आक्रियते अनया इति आकृति इति रूपेण तस्य तो आक्रियते बुद्धि शब्दौ अस्याः इत्याकृतिः एवं रूपेण तत्र व्युत्पत्तित्रयं तत्र दत्तं वर्तते तेन आकृति शब्दः अत्र भाष्ये आकृतिर्नाम सा इत्यत्र जातिवाचकः एव भवति इयमेव व्युत्पत्तिः तत्र नागेश भट्टेनापि दत्ता वर्तते आक्रियते व्यवच्छिद्यते स्वाश्रयो अनया इति आकृतिः जातिः तो इत्थम् आकृति शब्दः अत्र न केवलम् अवयव संस्थान विशेष बोधकः भवति अपितु जाति बोधकोऽपि वर्तते एतत्सर्वमादायैव आकृतिर्नाम सा इति कथनं वर्तते भाष्यकारस्य अपि च एका अपरा अपि तत्र विचारसरणि भवितुमर्हति वस्तुतः जाति ग्रहणं यया रीत्या भवति तत्र आकृतेः प्राधान्यं दृश्यते अयं मनुष्यः अयं पशुः अयं पक्षी अयं वृक्षः अयं पर्वतः अयं कीटः इत्यादि व्यवहारः कथं भवति आकृतिं दृष्ट्वैव तर्हि जातिग्रहण विषये आकृतेः ग्रहणम् अतीव आवश्यकं भवति इति कृत्वा आकृतेः प्राधान्यं दृश्यते अतएव भाष्यकारः आकृतिर्नाम सा इत्युच्यते यतोहि आकृत्या एव जातेः सम्यक्तया ज्ञानं भवितुमर्हति तर्हि अयमपि विचारः कर्तुं शक्यते अनया रीत्या इत्थं तत्र अपि च या जातिः सा तत्र जात्याश्रये सर्वथा अभिन्नतया प्रतीयते एतत् सर्वं विचार्यैव अत्र उत्तरं भवति भाष्यकारस्य नेत्याः आकृतिर्नाम सा तर्हि यदा द्रव्यं शब्दः नास्ति क्रिया शब्दः नास्ति गुणः शब्दः नास्ति जातिः शब्दः नास्ति तर्हि कः शब्दः इत्यपि विचारः भवति यतो शब्दविषये कश्चन तादृशः विचारः एव नागतः
एते अयं शब्दः यद्यपि एते विकल्पाः उत्थापिताः वर्तन्ते किन्तु सत्स्वपि एतेषु बहुषु विकल्पेषु कश्चनपि विकल्पः आचार्येण नैव स्वीकृतः वर्तते। अतएव तत्र प्रश्नः पुनः भवति कस्तर्हि शब्दः, अर्थात शब्दाभिधेयः कः भवेत्। तो अत्र एकं ज्ञानं तु जातं यत् द्रव्य क्रिया गुण जातिषु कश्चन तत्र शब्दः नास्ति। तर्हि कः शब्दः इति प्रश्नः। भाष्यकारः वदति सिद्धान्तत्वेन येनोच्चारितेन सासना लांगूल ककुद खुर विषाणीनां संप्रत्ययो भवति स शब्दः। येन उच्चारितेन अस्माभिः यः प्रतिपादितं यत् शब्दार्थयोः सम्बन्धः नित्यः वर्तते। अतएव वार्तिककारेण सिद्धे शब्दार्थ संबंधे इति वार्तिके शब्दः सिद्धः तस्य अर्थोऽपि सिद्धः तयोः वाच्यवाचक भाव संबंधोऽपि सिद्धः इत्यादि रूपेण तत्र प्रतिपादितम् भाष्यकारेण। तत्र अत्रैव अग्रे तस्य अध्ययनं भविष्यति। अतएव अत्र कः शब्द इति विषये उत्तरति येनोच्चारितेन सासना लांगूल ककुदकुर विषाणीनां संप्रत्ययः भवति स शब्दः। अर्थात यस्य शब्दस्य यदा उच्चारणं वयं कुर्मः तेन उच्चारितेन शब्देन कस्यचित् अर्थविशेषस्य ग्रहणं क्रियते। यथा गौः इति उच्चारितेन शब्देन कश्चन प्राणिविशेषः गृह्यते यः सासनावान् लांगूलवान् ककुदवान् खुरवान् विषाणवान् वर्तते तस्य ग्रहणं भवति। एवं घट इति शब्द घटे उच्चारितेन घटेन इति शब्देन कम्बुग्रीवादिमत् व्यक्ति विशेषस्य ग्रहणं भवति। एवं पट इति कथनेन तर्हि तंतु समुदाय व्यवस्थित वस्तु विशेषस्य ग्रहणं भवति। इत्थं प्रत्येकं शब्दः तदर्थस्य बोधकः भवति। अनेन ज्ञायते येन उच्चारितेन शब्देन कस्यचित् अर्थविशेषस्य ग्रहणं भवति सः अर्थबोधकः एव शब्दः कथ्यते इति तात्पर्यम् आयाति। किन्तु तस्य शब्दस्य किं स्वरूपं भवेत्। यतोहि लोके तत्र यथा नागेश भट्टेन शब्दस्य लक्षणं तत्र कृतम् आसीत् यत् सामान्य व्यतिरिक्तत्वे सति श्रोतेन्द्रिय ग्राह्यत्वं शब्दत्वम्। न्यायशास्त्रेपि श्रोत्रग्राह्यः गुणः शब्दः इत्युक्तं वर्तते। तर्हि श्रोत्रेन्द्रियग्राह्यः यः शब्दः वर्तते तेन अर्थबोधः भवितुमर्हति न वा तार्किकदृष्ट्या इति विचारणीयं वर्तते। तर्कदृष्ट्या न तु तार्किकदृष्ट्या तर्कदृष्ट्या। प्रायः तत्र किं भवति ज्ञानम् इच्छा क्रिया। तो एते सर्वे क्षणद्वयावस्थायिनः भवन्ति। उत्पद्यते तिष्ठति नश्यति इति रीति भवति।
यथा ज्ञानमपि उत्पद्यते तिष्ठति नश्यति, इच्छापि उत्पद्यते तिष्ठति नश्यति, क्रियापि उत्पद्यते नश्यति उत्पद्यते तिष्ठति नश्यति। तो अनया रीत्या यदा विचारः भवति तदा प्रथम क्षणे यस्मिन् क्षणे तत् उत्पद्यते तस्मिन् क्षणे तस्य सत्ता भवति। अनन्तरं द्वितीय क्षणे तस्य तिष्ठति, यतोहि उत्पत्त्यनन्तरं तद्वस्तु तिष्ठति। अतः ज्ञानमपि तिष्ठति, इच्छापि तिष्ठति, प्रयत्नमपि तिष्ठति, क्रियापि तिष्ठति इति वक्तुं शक्यते। तो यदा ज्ञानम् इच्छा क्रिया क्षणाद्वयं स्थायी भवति तर्हि शब्दोच्चारणं क्रियारूपं वर्तते। एकस्मिन् क्षणे उपपद्यते द्वितीये क्षणे तिष्ठति। यदा राम इति वदामः उच्चारयामः तदा तत्र चत्वारि अक्षराणि भवन्ति। र इति, आ इति, म इति, अ इति। तत्र रकारोत्तर आकारोत्तर मकारोत्तरम् अकारत्वम्। तो यदा र इत्यस्य अनन्तरं म इत्यस्य उच्चारणं भवति तर्हि र अ इति नश्यति। तर्हि सम्पूर्णस्य राम इति स्वरूपस्य अभावात् कथम रामपदेन व्यक्तिविशेषस्य ग्रहणं स्यात् इति सम्यक् विचारः वर्तते। अतएव वैयाकरणाः स्फोटात्मकस्य शब्दस्य ग्रहणं कुर्वन्ति। नागेशभट्टः अतएव कथयति तत्र कैयटः पूर्वं प्रतिपादयति वैयाकरणाः वर्ण व्यतिरिक्तस्य पदस्य वाक्यस्य वा वाचकत्वम् इच्छन्ति। वैयाकरणाः वर्ण व्यतिरिक्तस्य पदस्य वाक्यस्य वा वाचकत्वम् इच्छन्ति। यतोहि प्रायः किं विचारयन्ति एकस्मिन् विषये ते कथयन्ति यत् वर्णसमूहः पदं पदसमूहो वाक्यम्। वर्णाः एव पदरूपं गृह्णन्ति वाक्यरूपं वा गृह्णन्ति। अतः वर्णाः एव तत्र मुख्याः वर्तन्ते इति मीमांसकानां कथनं वर्तते, अथ च नैयायिकानां कथनं वर्तते। किन्तु वैयाकरणाः किं कथयन्ति तत्र वर्णे व्यतिरिक्तस्य पदस्य वाक्यस्य वा वाचकत्वम् इच्छन्ति। ते वर्णस्य वाचकत्वं न इच्छन्ति, पदस्य वाक्यस्य। तर्हि कथम एते पदस्य वाचकत्वम् इच्छन्ति, वाक्यस्य वाचकत्वम् इच्छन्ति, वर्णस्य वाचकत्वं कथं नेच्छन्ति इति तावद् विचारणीयमस्ति। वयं स्वकीय व्यवहार जगति किं कुर्मः? केवलं वयं पदानां वाक्यानामेव व्यवहारं कुर्मः। वर्णस्य क ख ग इत्यस्य व्यवहारे तादृशः प्रयोगः न भवति। क आगच्छतु, ख आगच्छतु, क करोतु, ख करोतु एवं रूपेण कश्चन व्यवहारः न भवति। तत्र पदस्य एव व्यवहारः भवति, वाक्यस्य। तत्रापि पदानामपि व्यवहारः तत्र वाक्यत्वेनैव भवति। अतएव भर्तृहरिः स्वकीये वाक्यपदीये वाक्यखण्डे तत्र 8 वाक्यानि सन्ति इति रूपेण तत्र प्रतिपादितम्। पदमेकं वाक्यम् इत्यपि तत्र वाक्यस्य एकं लक्षणं विचारितं वर्तते। तर्हि भवतः किं नाम? रमेशः इति। रमेशः इति कथनेन तत्र रमेशः इति एकं पदं, तत्रापि तद्वाक्यं भवति। अर्थात् यद्यपि सः वदति केवलं रमेश इति, किन्तु मम नाम रमेशः अस्ति इति सम्पूर्णे वाक्ये रमेश इति पदस्य शक्तिर्जायते, किन्तु उच्चारणं तु भवति केवलं रमेश इत्येव।
अतः रमेश इत्यपि वाक्यं भवति। भवान् किं करोति? खादामि। यदि केवलं खादामि इत्येव क्रिया वर्तते, किन्तु अहम् ओदनं करपट्टिकां वा फलं वा खादामि इति रूपेण तत्र तादृशः व्यवहारः भवति। सामान्यरूपेण वाक्येन तस्य कृते केवलम् एकं तिङन्तं पदं वर्तते, खादामि इति। तो तिङन्त पदमेकं वाक्यम् इत्यपि एकं लक्षणं तत्र आगतं वर्तते। इत्थम् अष्टौ वाक्यस्य लक्षणानि तत्र सन्ति। फलतः वाक्यानामेव प्रयोगः भवति सामान्यरूपेण सर्वत्र भाषासु। लोकव्यवहार, शास्त्रव्यवहारे, सामान्य शास्त्र, व्याकरण व्यतिरिक्त शास्त्रव्यवहारे। व्याकरणे तु पदानां आख्यानं वर्तते, अक्षराणां विचारः तादृशः भवति, तत्तु अन्यत्। किन्तु सामान्यरूपेण यत्र व्यवहारः शास्त्राणां भवति, लोके तादृशव्यवहारः भवति, सर्वत्र वाक्यानां व्यवहारः भवति। वयमपि वाक्यानाम् उपयोगं तथा कुर्मः। तो तत्तर्हि वर्णानां व्यवहारः कुत्र वर्तते? तो शिक्षणावस्थायां वयं तत्र वर्णमालायाः ज्ञानं कुर्मः। एवमेव तत्र गणनाव्यवहारे संख्यानां ज्ञानं कुर्मः। किन्तु तैः वर्णैः तत्र लोकव्यवहारे तादृशः प्रयोगः न भवति। केवलं पदानां वाक्यानां तादृशपरिज्ञानाय एव तादृशः प्रयोगः भवति। तर्हि ते शब्दाः ये प्रयुक्ताः वर्तन्ते वर्णरूपेण, तेषां केवलं शिक्षणावस्थायां तादृशः प्रयोगः भवति, किन्तु सामान्यरूपेण तादृशः प्रयोगः न वर्तते। अत एव भाष्यकारः सर्वत्र स्फोटस्यैव ग्रहणं कृतवान्। तस्यैव भाष्यसिद्धान्तस्य आश्रयणं विधाय अयम् आचार्यः कैयटः कथयति, वैयाकरणाः वर्णव्यतिरिक्तस्य पदस्य वाक्यस्य वा वाचकत्वम् इच्छन्ति। अग्रे कथयन्ति, वर्णानां प्रत्येकं वाचकत्वे द्वितीयवर्णोच्चारणानर्थक्य प्रसंगात्। अगर यदि प्रत्येकं वर्णाः वाचकाः भवन्ति, तर्हि एकेनैव वर्णस्य उच्चारणेन अर्थबोधः स्यात् चेत् तर्हि द्वितीयादिवर्णस्य उच्चारणस्य आवश्यकता न स्यात्। एवं रीत्या कश्चन विचारः कृतः वर्तते। तर्हि अत्र कः पक्षः स्यात्? उत्पत्तिपक्षः स्यात् अथवा तत्र अभिव्यक्तिपक्षः स्यात् अथवा व्यङ्ग्यपक्षः स्यात् इति भूयान् विचारः वर्तते। एतस्मिन् विषये वयं श्वः विचारं कृता स्मः। अद्य अत्रैव विरम्यते। किन्तु समेषां कृते निवेदनमस्ति, समयेन सर्वैः तत्र एतस्मिन् प्रक्रमे तत्र उपस्थितव्यं, येन तत्र अस्माकम् अपि उत्साहः तादृशः भवेत्, येन अयं कार्यक्रमः तत्र शोभनतया प्रचलेत्। अपि च एकमपि निवेदनं समेषां कृते वर्तते, यत्र कस्यचिदपि काश्चन जिज्ञासाः सन्ति तर्हि ताः जिज्ञासाः राजकुमाराय प्रेषितव्याः। सः मां सूचयिष्यति। तासां सर्वासां समाधानं व्याख्यानसमये अयं जनः करिष्यति। साधु सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।